स्वाहा अग्नये मङ्गलानाम् द्वागणपतिकम् भवामहे कविम् कवीनामुपमश्रदस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्तदा न शृण्वन् नो चेदसाधनघ् स्वाहा श्रीमहागणाधिपतयिगम् ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि दन्तिगणपदं नक्रतुण्डायन्ति स्वाहा दन्तिगणपदं तदृशाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् स्वाहा दन्तिगणपदैदं नमृशाय विद्महे वक्रतुण्डाय धीमहि तन्नो प्रचोदयात् स्वाहा

उन्नत व्यापार धन दिनु्यर्धम प्रयत्न कार्य भूगृहलाभाग्रह धनलक्ष्मीकटाक्षता सिद्ध्यर्थम सर्वधदेह अनाग्यबाधद समस्त आकस्मिक अकामृर्चुबाधाद आकस्म निवारणार्थम सर्वे जनानां कुटुंब संरक्षणार्थम उन्नता उद्योग कल्याण सत्सान्य मया संकल्पित पूर्वक कार्तीक का अमावास्यायाम् अन्योन्यब्राह्मणसहायेषु श्रीमाता ज्योतिषालयपीठस्थितानां यज्ञशालमण्डपे सर्वदाः श्रीबृहस्पतिग्रहदेवता पाशुपतरुद्र हवनार्धे नक्षत्रनवनवग्रहसहिता मृत्युञ्जया होमानन्तरे पूर्णाहुति अनन्तरे सर्वदा मयमानस्यानां रक्षार्धम् आद्यनारीकेल <coughs> आद्य संहिता नारी गेला फलां समर्पयामि यापलनीर्या अपला पुष्पायश्च पुष्पने बृहस्पति प्रसोता स्नानो मुंचंत्वगम् हसः इग्नेश्वरा अनुग्रह प्रसाद सिद्धि रस्तो अधान यो वेदां ब्राह्मणो वेदा अमृतेनावृताम पुरे तस्मै ब्रह्म च ब्रह्म च आयो कीर्तिम् प्रजाम् ददोः भागधेयै प्रणयति ब्राह्मण आर्षेयमुद्धरे तु ब्राह्मणो वै सर्वा देवताः सर्वाभिरेवैनम् देवताभिरुद्धरति या वर देवै देवतास्ता सर्ववेदविद्व ब्राह्मणे वसन्ते तस्माद् ब्राह्मणेभ्य वेदविद्योदि वेदिवे नमस्कुरया नस्लीलं कीर्तये देतायेव देवता प्रीणाते ्या अरन्तरायाय सर्वस्तो मोति रात्र उत्तममहर्भवति सर्वस्याप्त्यै सर्वस्य जिच्चे सर्वमेव तेनाप्नोति सर्वम्

आयुर्धा आयुर्ध अशो जुषा नो घृत प्रतीको घृत येधी ओम मधुजाधुव्यों देश पुत्रा दिव शतम भवती शतायु पुष्रिय आयुष्येन्द्रि प्रतिष्ठती मम यमानस्य आचन्द्रार्कम् आयुरारोग्य भोगभाग्याभि अखण्ड उन्नत वृत्ति उद्योग व्यापार दिनदिनाभिवृद्धिरस्तु बृहस्पतिग्रहानुग्रहसिद्धिरस्तु मृत्युञ्जेश्वरानुग्रहसिद्धिरस्तु दीपं शिवं शिवं महुकाररूपं शिवं शिवं महासूर्यचन्द्राग्निनेत्रं प